ഓം ശ്രീ ബാലസായിരാം ദശക മുപ്പത്തിയേഴ് ശ്രീകൃഷ്ണ അവതാര പ്രസ്താവണ അവതാരത്തിൻ തുടക്കം സാധ്രാനന്ദതോഹരിപുരാ ദൈവാസുരേ സങ്കരേ ത്കൃത് അമ ശേഷം त्यशाम्भूदलजन्मना दितिभुवां भारेण दूरार्धिता भूमिः प्रापविरिञ्च माश्रितपतं देवैः पुरैवाघतैः हाहा दुर्जन भूरिभारमथितां पाथो निधौ पादुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानि विवशाम् इत्यादि प्रचुरप्रलाभविवशाम् आलोक्यधातामहीं देवानां वदनानि वीक्ष्य परितः तद्यौ भवन्तं हरे ूचेचाम्बुजभूरमून इसुराः सत्यं दरिद्र्या वचः नन्वस्या भवतां च रक्षणविधो दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसर वयमितः गत्वा पयो वारिधिं न त्वा तं स्तुमहे जवाधिति ययुः साकं तवाकेतनं ते मुग्धानिलशालिदुग्धजलदेहे तिरङ्घता सङ्गताः मनसः तावत् स पाथोज भूः त्वत्पाचं हृदये निशम्य सकलान् आनन्दयन्नु शिवान् आख्यादः परमात्मना स्वयमहं वाक्यं तथा कर्ण्यता जानेति न च जाने दीनदशामहं दिविषथां भूमेश्च भीमैर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमितित्वधीयवचनं। त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्देष्वीष गधेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्य धन्यां देवकनन्दना उत वहत् राजा तदीय सहजः कंसोऽथ सम्मानयन् एतौ सूथतया गतः पथिरथे व्योमोथया त्वद्गिरा अस्यास्त्वामधिदुष्टमष्टमसुथः हन्तेति हन्तेरितः सन्त्रासात्स तु हन्तुमन्ति कघतां तन्वीं कृपाणि मधात् गृहानिकुषुता कलमती शौरेशि सांध्वन नो मुंचं पुनरात्मजिरा प्रीथया तो गृहाँसातमी स्नेह ना सौ दुष्टा देव पुष्टकरुणा दृष्टा हि धीरे गता तावत्त्वन्मनसैव नारतमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुरा सुराश्चयधवः जानासि किन्न प्रभो मायावी सहरिर्भवद् वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य शौरेश्च सूनू हन् प्राप्ते सप्तमगर्भतां महीपथौ त्वत्प्रेरणान्म प्राप्ते गर्भ महिपत त्या नीते माधवरोमी भो हो कात्मा देवक्या जठरम विविशिथ विभो संस्तूय मानसुरैहि सत्वं कृष्ण विधूय रोगपटली भक्तिं पर देहि मे